श्री सूर्य स्तोत्रम्। ब्रह्मा विष्णुश्च रुद्रश्च ईश्वरश्च सदाशिवः पञ्चब्रह्ममयाकारः येन जाता नमामि तम्। कालात्मा सर्वभूतात्मा वेदात्मा विश्वतोमुखः जन्ममृत्युजराव्याधि संसारभयनाशनः ब्रह्मस्वरूप उदये मध्याह्ने तु सदाशिवः अस्तकाले स्वयं विष्णुस्त्रयीमूर्तिः दिवाकरः। एकचक्रो रथो यस्य दिव्यः कनकभूषितः सोऽयं भवतु नः प्रीतः पद्महस्तो दिवाकरः। पद्महस्तः परं ज्योतिः परेशाय नमो नमः। अण्डयोने कर्मसाक्षिन् आदित्याय नमो नमः। कमलासन देवेश कर्मसाक्षिन् नमो नमः। धर्ममूर्ते दयामूर्ते तत्त्वमूर्ते नमो नमः। सकलेशाय सूर्याय सर्वज्ञाय नमो नमः। क्षयापस्मारगुल्मादि व्याधिहन्त्रे नमो नमः। सर्वज्वरहरं चैव सर्वरोगनिवारणं स्तोत्रमेतच्छिवप्रोक्तं सर्वसिद्धिकरं परं सर्वसम्पत्करं चैव सर्वाभीष्टप्रदायकं। ब्रह्मा विष्णुश्च रुद्रश्च ईश्वरश्च सदाशिवः पञ्चब्रह्ममयाकारः येन जाता नमामि तम्। कालात्मा सर्वभूतात्मा वेदात्मा विश्वतोमुखः जन्ममृत्युजराव्याधि संसारभयनाशनः ब्रह्मस्वरूप उदये मध्याह्ने तु सदाशिवः अस्तकाले स्वयं विष्णुस्त्रयीमूर्तिः दिवाकरः। एकचक्रो रथो यस्य दिव्यः कनकभूषितः सोऽयं भवतु नः प्रीतः पद्महस्तो दिवाकरः। पद्महस्तः परं ज्योतिः परेशाय नमो नमः। अण्डयोने कर्मसाक्षिन् आदित्याय नमो नमः। कमलासन देवेश कर्मसाक्षिन् नमो नमः। धर्ममूर्ते दयामूर्ते तत्त्वमूर्ते नमो नमः। सकलेशाय सूर्याय सर्वज्ञाय नमो नमः। क्षयापस्मारगुल्मादि व्याधिहन्त्रे नमो नमः। सर्वज्वरहरं चैव सर्वरोगनिवारणं स्तोत्रमेतच्छिवप्रोक्तं सर्वसिद्धिकरं परं सर्वसम्पत्करं चैव सर्वाभीष्टप्रदायकं। ब्रह्मा विष्णुश्च रुद्रश्च ईश्वरश्च सदाशिवः पञ्चब्रह्ममयाकारः येन जाता नमामि तम्। कालात्मा सर्वभूतात्मा वेदात्मा विश्वतोमुखः जन्ममृत्युजराव्याधि संसारभयनाशनः। ब्रह्मस्वरूप उदये मध्याह्ने तु सदाशिवः। अस्तकाले स्वयं विष्णुस्त्रयीमूर्तिः दिवाकरः। एकचक्रो रथो यस्य दिव्यः कनकभूषितः। सोऽयं भवतु नः प्रीतः पद्महस्तो दिवाकरः। पद्महस्तः परं ज्योतिः परेशाय नमो नमः। अण्डयोने कर्मसाक्षिन् आदित्याय नमो नमः। कमलासन देवेश कर्मसाक्षिन् नमो नमः। धर्ममूर्ते दयामूर्ते तत्त्वमूर्ते नमो नमः। सकलेशाय सूर्याय सर्वज्ञाय नमो नमः। क्षयापस्मारगुल्मादि व्याधिहन्त्रे नमो नमः। सर्वज्वरहरं चैव सर्वरोगनिवारणं स्तोत्रमेतच्छिवप्रोक्तं सर्वसिद्धिकरं परं। सर्वसम्पत्करं चैव सर्वाभीष्टप्रदायकं। ब्रह्मा विष्णुश्च रुद्रश्च ईश्वरश्च सदाशिवः। पञ्चब्रह्ममयाकारः येन जाता नमामि तं। कालात्मा सर्वभूतात्मा वेदात्मा विश्वतोमुखः। जन्ममृत्युजराव्याधि संसारभयनाशनः। ब्रह्मस्वरूप उदये मध्याह्ने तु सदाशिवः। अस्तकाले स्वयं विष्णुस्त्रयीमूर्तिः दिवाकरः। एकचक्रो रथो यस्य दिव्यः कनकभूषितः। सोऽयं भवतु नः प्रीतः पद्महस्तो दिवाकरः। पद्महस्तः परं ज्योतिः परेशाय नमो नमः। अण्डयोने कर्मसाक्षिन् आदित्याय नमो नमः। कमलासन देवेश कर्मसाक्षिन् नमो नमः। धर्ममूर्ते दयामूर्ते तत्त्वमूर्ते नमो नमः। सकलेशाय सूर्याय सर्वज्ञाय नमो नमः। क्षयापस्मारगुल्मादि व्याधिहन्त्रे नमो नमः। सर्वज्वरहरं चैव सर्वरोगनिवारणं स्तोत्रमेतच्छिवप्रोक्तं सर्वसिद्धिकरं परं। सर्वसम्पत्करं चैव सर्वाभीष्टप्रदायकं। ब्रह्मा विष्णुश्च रुद्रश्च ईश्वरश्च सदाशिवः। पञ्चब्रह्ममयाकारः येन जाता नमामि तं। कालात्मा सर्वभूतात्मा वेदात्मा विश्वतोमुखः। जन्ममृत्युजराव्याधि संसारभयनाशनः। ब्रह्मस्वरूप उदये मध्याह्ने तु सदाशिवः। अस्तकाले स्वयं विष्णुस्त्रयीमूर्तिः दिवाकरः। एकचक्रो रथो यस्य दिव्यः कनकभूषितः। सोऽयं भवतु नः प्रीतः पद्महस्तो दिवाकरः। पद्महस्तः परं ज्योतिः परेशाय नमो नमः। अण्डयोने कर्मसाक्षिन् आदित्याय नमो नमः। कमलासन देवेश कर्मसाक्षिन् नमो नमः। धर्ममूर्ते दयामूर्ते तत्त्वमूर्ते नमो नमः। सकलेशाय सूर्याय सर्वज्ञाय नमो नमः। क्षयापस्मारगुल्मादि व्याधिहन्त्रे नमो नमः। सर्वज्वरहरं चैव सर्वरोगनिवारणं स्तोत्रमेतच्छिवप्रोक्तं सर्वसिद्धिकरं परं। सर्वसम्पत्करं चैव सर्वाभीष्टप्रदायकं। ब्रह्मा विष्णुश्च रुद्रश्च ईश्वरश्च सदाशिवः। पञ्चब्रह्ममयाकाराः येन जाता नमामि तं। कालात्मा सर्वभूतात्मा वेदात्मा विश्वतोमुखः। जन्ममृत्युजराव्याधि संसारभयनाशनः। ब्रह्मस्वरूप उदये मध्याह्ने तु सदाशिवः। अस्तकाले स्वयं विष्णुस्त्रयीमूर्तिः दिवाकरः। एकचक्रो रथो यस्य दिव्यः कनकभूषितः। सोऽयं भवतु नः प्रीतः पद्महस्तो दिवाकरः। पद्महस्तः परं ज्योतिः परेशाय नमो नमः। अण्डयोने कर्मसाक्षिन् आदित्याय नमो नमः। कमलासन देवेश कर्मसाक्षिन् नमो नमः। धर्ममूर्ते दयामूर्ते तत्त्वमूर्ते नमो नमः। सकलेशाय सूर्याय सर्वज्ञाय नमो नमः। क्षयापस्मारगुल्मादि व्याधिहन्त्रे नमो नमः। सर्वज्वरहरं चैव सर्वरोगनिवारणं स्तोत्रमेतच्छिवप्रोक्तं सर्वसिद्धिकरं परं। सर्वसम्पत्करं चैव सर्वाभीष्टप्रदायकं। ब्रह्मा विष्णुश्च रुद्रश्च ईश्वरश्च सदाशिवः। पञ्चब्रह्ममयाकाराः येन जाता नमामि तं। कालात्मा सर्वभूतात्मा वेदात्मा विश्वतोमुखः। जन्ममृत्युजराव्याधि संसारभयनाशनः। ब्रह्मस्वरूप उदये मध्याह्ने तु सदाशिवः। अस्तकाले स्वयं विष्णुस्त्रयीमूर्तिः दिवाकरः। एकचक्रो रथो यस्य दिव्यः कनकभूषितः। सोऽयं भवतु नः प्रीतः पद्महस्तो दिवाकरः। पद्महस्तः परं ज्योतिः परेशाय नमो नमः। अण्डयोने कर्मसाक्षिन् आदित्याय नमो नमः। कमलासन देवेश कर्मसाक्षिन् नमो नमः। धर्ममूर्ते दयामूर्ते तत्त्वमूर्ते नमो नमः। सकलेशाय सूर्याय सर्वज्ञाय नमो नमः। क्षयापस्मारगुल्मादि व्याधिहन्त्रे नमो नमः। सर्वज्वरहरं चैव सर्वरोगनिवारणं। स्तोत्रमेतच्छिवप्रोक्तं सर्वसिद्धिकरं परं। सर्वसम्पत्करं चैव सर्वाभीष्टप्रदायकम्। ब्रह्मा विष्णुश्च रुद्रश्च ईश्वरश्च सदाशिवः। पञ्चब्रह्ममयाकाराः येन जाता नमामि तम्। कालात्मा सर्वभूतात्मा वेदात्मा विश्वतोमुखः। जन्ममृत्युजराव्याधि संसारभयनाशनः। ब्रह्मस्वरूप उदये मध्याह्ने तु सदाशिवः। अस्तकाले स्वयं विष्णुस्त्रयीमूर्तिः दिवाकरः। एकचक्रो रथो यस्य दिव्यः कनकभूषितः। सोऽयं भवतु नः प्रीतः पद्महस्तो दिवाकरः। पद्महस्तः परं ज्योतिः परेशाय नमो नमः। अण्डयोने कर्मसाक्षिन् आदित्याय नमो नमः। कमलासन देवेश कर्मसाक्षिन् नमो नमः। धर्ममूर्ते दयामूर्ते तत्त्वमूर्ते नमो नमः। सकलेशाय सूर्याय सर्वज्ञाय नमो नमः। क्षयापस्मारगुल्मादि व्याधिहन्त्रे नमो नमः। सर्वज्वरहरं चैव सर्वरोगनिवारणं। स्तोत्रमेतच्छिवप्रोक्तं सर्वसिद्धिकरं परं। सर्वसम्पत्करं चैव सर्वाभीष्टप्रदायकम्। ब्रह्मा विष्णुश्च रुद्रश्च ईश्वरश्च सदाशिवः। पञ्चब्रह्ममयाकाराः येन जाता नमामि तम्। कालात्मा सर्वभूतात्मा वेदात्मा विश्वतोमुखः। जन्ममृत्युजराव्याधि संसारभयनाशनः। ब्रह्मस्वरूप उदये मध्याह्ने तु सदाशिवः। अस्तकाले स्वयं विष्णुस्त्रयीमूर्तिः दिवाकरः। एकचक्रो रथो यस्य दिव्यः कनकभूषितः। सोऽयं भवतु नः प्रीतः पद्महस्तो दिवाकरः। पद्महस्तः परं ज्योतिः परेशाय नमो नमः। अण्डयोने कर्मसाक्षिन् आदित्याय नमो नमः। कमलासन देवेश कर्मसाक्षिन् नमो नमः। धर्ममूर्ते दयामूर्ते तत्त्वमूर्ते नमो नमः। सकलेशाय सूर्याय सर्वज्ञाय नमो नमः। क्षयापस्मारगुल्मादि व्याधिहन्त्रे नमो नमः। सर्वज्वरहरं चैव सर्वरोगनिवारणं। स्तोत्रमेतच्छिवप्रोक्तं सर्वसिद्धिकरं परं। सर्वसम्पत्करं चैव सर्वाभीष्टप्रदायकम्। ब्रह्मा विष्णुश्च रुद्रश्च ईश्वरश्च सदाशिवः। पञ्चब्रह्ममयाकाराः येन जाता नमामि तम्। कालात्मा सर्वभूतात्मा वेदात्मा विश्वतोमुखः। जन्ममृत्युजराव्याधि संसारभयनाशनः। ब्रह्मस्वरूप उदये मध्याह्ने तु सदाशिवः। अस्तकाले स्वयं विष्णुस्त्रयीमूर्तिः दिवाकरः। एकचक्रो रथो यस्य दिव्यः कनकभूषितः। सोऽयं भवतु नः प्रीतः पद्महस्तो दिवाकरः। पद्महस्तः परं ज्योतिः परेशाय नमो नमः। अण्डयोने कर्मसाक्षिन् आदित्याय नमो नमः। कमलासन देवेश कर्मसाक्षिन् नमो नमः। धर्ममूर्ते दयामूर्ते तत्त्वमूर्ते नमो नमः। सकलेशाय सूर्याय सर्वज्ञाय नमो नमः। क्षयापस्मारगुल्मादि व्याधिहन्त्रे नमो नमः। सर्वज्वरहरं चैव सर्वरोगनिवारणं। स्तोत्रमेतच्छिवप्रोक्तं सर्वसिद्धिकरं परं। सर्वसम्पत्करं चैव सर्वाभीष्टप्रदायकं। ब्रह्मा विष्णुश्च रुद्रश्च ईश्वरश्च सदाशिवः। पञ्चब्रह्ममयाकाराः येन जाता नमामि तं। कालात्मा सर्वभूतात्मा वेदात्मा विश्वतोमुखः। जन्ममृत्युजराव्याधि संसारभयनाशनः। ब्रह्मस्वरूप उदये मध्याह्ने तु सदाशिवः। अस्तकाले स्वयं विष्णुस्त्रयीमूर्तिः दिवाकरः। एकचक्रो रथो यस्य दिव्यः कनकभूषितः। सोऽयं भवतु नः प्रीतः पद्महस्तो दिवाकरः। पद्महस्तः परं ज्योतिः परेशाय नमो नमः। अण्डयोने कर्मसाक्षिन् आदित्याय नमो नमः। कमलासन देवेश कर्मसाक्षिन् नमो नमः। धर्ममूर्ते दयामूर्ते तत्त्वमूर्ते नमो नमः। सकलेशाय सूर्याय सर्वज्ञाय नमो नमः। क्षयापस्मारगुल्मादि व्याधिहन्त्रे नमो नमः। सर्वज्वरहरं चैव सर्वरोगनिवारणं। स्तोत्रमेतच्छिवप्रोक्तं सर्वसिद्धिकरं परं। सर्वसम्पत्करं चैव सर्वाभीष्टप्रदायकं। ब्रह्मा विष्णुश्च रुद्रश्च ईश्वरश्च सदाशिवः। पञ्चब्रह्ममयाकाराः येन जाता नमामि तं। कालात्मा सर्वभूतात्मा वेदात्मा विश्वतोमुखः। जन्ममृत्युजराव्याधि संसारभयनाशनः। ब्रह्मस्वरूप उदये मध्याह्ने तु सदाशिवः। अस्तकाले स्वयं विष्णुस्त्रयीमूर्तिः दिवाकरः। एकचक्रो रथो यस्य दिव्यः कनकभूषितः। सोऽयं भवतु नः प्रीतः पद्महस्तो दिवाकरः। पद्महस्तः परं ज्योतिः परेशाय नमो नमः। अण्डयोने कर्मसाक्षिन् आदित्याय नमो नमः। कमलासन देवेश कर्मसाक्षिन् नमो नमः। धर्ममूर्ते दयामूर्ते तत्त्वमूर्ते नमो नमः। सकलेशाय सूर्याय सर्वज्ञाय नमो नमः। क्षयापस्मारगुल्मादि व्याधिहन्त्रे नमो नमः। सर्वज्वरहरं चैव सर्वरोगनिवारणं स्तोत्रमेतच्छिवप्रोक्तं सर्वसिद्धिकरं परं सर्वसम्पत्करं चैव सर्वाभीष्टप्रदायकं। ब्रह्मा विष्णुश्च रुद्रश्च ईश्वरश्च सदाशिवः पञ्चब्रह्ममयाकाराः येन जाता नमामि तं। कालात्मा सर्वभूतात्मा वेदात्मा विश्वतोमुखः जन्ममृत्युजराव्याधि संसारभयनाशनः। ब्रह्मस्वरूप उदये मध्याह्ने तु सदाशिवः अस्तकाले स्वयं विष्णुस्त्रयीमूर्तिः दिवाकरः। एकचक्रो रथो यस्य दिव्यः कनकभूषितः सोऽयं भवतु नः प्रीतः पद्महस्तो दिवाकरः। पद्महस्तः परं ज्योतिः परेशाय नमो नमः। अण्डयोने कर्मसाक्षिन् आदित्याय नमो नमः। कमलासन देवेश कर्मसाक्षिन् नमो नमः। धर्ममूर्ते दयामूर्ते तत्त्वमूर्ते नमो नमः। सकलेशाय सूर्याय सर्वज्ञाय नमो नमः। क्षयापस्मारगुल्मादि व्याधिहन्त्रे नमो नमः। सर्वज्वरहरं चैव सर्वरोगनिवारणं स्तोत्रमेतच्छिवप्रोक्तं सर्वसिद्धिकरं परं सर्वसम्पत्करं चैव सर्वाभीष्टप्रदायकं। ब्रह्मा विष्णुश्च रुद्रश्च ईश्वरश्च सदाशिवः पञ्चब्रह्ममयाकाराः येन जाता नमामि तं। कालात्मा सर्वभूतात्मा वेदात्मा विश्वतोमुखः जन्ममृत्युजराव्याधि संसारभयनाशनः। ब्रह्मस्वरूप उदये मध्याह्ने तु सदाशिवः अस्तकाले स्वयं विष्णुस्त्रयीमूर्तिः दिवाकरः। एकचक्रो रथो यस्य दिव्यः कनकभूषितः सोऽयं भवतु नः प्रीतः पद्महस्तो दिवाकरः। पद्महस्तः परं ज्योतिः परेशाय नमो नमः। अण्डयोने कर्मसाक्षिन् आदित्याय नमो नमः। कमलासन देवेश कर्मसाक्षिन् नमो नमः। धर्ममूर्ते दयामूर्ते तत्त्वमूर्ते नमो नमः। सकलेशाय सूर्याय सर्वज्ञाय नमो नमः। क्षयापस्मारगुल्मादि व्याधिहन्त्रे नमो नमः। सर्वज्वरहरं चैव सर्वरोगनिवारणं स्तोत्रमेतच्छिवप्रोक्तं सर्वसिद्धिकरं परं सर्वसम्पत्करं चैव सर्वाभीष्टप्रदायकं। ब्रह्मा विष्णुश्च रुद्रश्च ईश्वरश्च सदाशिवः पञ्चब्रह्ममयाकाराः येन जाता नमामि तं। कालात्मा सर्वभूतात्मा वेदात्मा विश्वतोमुखः जन्ममृत्युजराव्याधि संसारभयनाशनः ब्रह्मस्वरूप उदये मध्याह्ने तु सदाशिवः अस्तकाले स्वयं विष्णुस्त्रयीमूर्तिः दिवाकरः एकचक्रो रथो यस्य दिव्यः कनकभूषितः सोऽयं भवतु नः प्रीतः पद्महस्तो दिवाकरः पद्महस्तः परं ज्योतिः परेशाय नमो नमः। अण्डयोने कर्मसाक्षिन् आदित्याय नमो नमः। कमलासन देवेश कर्मसाक्षिन् नमो नमः। धर्ममूर्ते दयामूर्ते तत्त्वमूर्ते नमो नमः। सकलेशाय सूर्याय सर्वज्ञाय नमो नमः। क्षयापस्मारगुल्मादि व्याधिहन्त्रे नमो नमः। सर्वज्वरहरं चैव सर्वरोगनिवारणं स्तोत्रमेतच्छिवप्रोक्तं सर्वसिद्धिकरं परं सर्वसम्पत्करं चैव सर्वाभीष्टप्रदायकं। ब्रह्मा विष्णुश्च रुद्रश्च ईश्वरश्च सदाशिवः पञ्चब्रह्ममयाकाराः येन जाता नमामि तं। कालात्मा सर्वभूतात्मा वेदात्मा विश्वतोमुखः जन्ममृत्युजराव्याधि संसारभयनाशनः ब्रह्मस्वरूप उदये मध्याह्ने तु सदाशिवः अस्तकाले स्वयं विष्णुस्त्रयीमूर्तिः दिवाकरः एकचक्रो रथो यस्य दिव्यः कनकभूषितः सोऽयं भवतु नः प्रीतः पद्महस्तो दिवाकरः पद्महस्तः परं ज्योतिः परेशाय नमो नमः। अण्डयोने कर्मसाक्षिन् आदित्याय नमो नमः। कमलासन देवेश कर्मसाक्षिन् नमो नमः। धर्ममूर्ते दयामूर्ते तत्त्वमूर्ते नमो नमः। सकलेशाय सूर्याय सर्वज्ञाय नमो नमः। क्षयापस्मारगुल्मादि व्याधिहन्त्रे नमो नमः। सर्वज्वरहरं चैव सर्वरोगनिवारणं स्तोत्रमेतच्छिवप्रोक्तं सर्वसिद्धिकरं परं सर्वसम्पत्करं चैव। सर्वाभीष्टप्रदायकम्। ब्रह्मा विष्णुश्च रुद्रश्च ईश्वरश्च सदाशिवः। पञ्चब्रह्ममयाकाराः येन जाता नमामि तम्। कालात्मा सर्वभूतात्मा वेदात्मा विश्वतोमुखः। जन्ममृत्युजराव्याधि संसारभयनाशनः। ब्रह्मस्वरूप उदये मध्याह्ने तु सदाशिवः। अस्तकाले स्वयं विष्णुस्त्रयीमूर्तिः दिवाकरः। एकचक्रो रथो यस्य दिव्यः कनकभूषितः। सोऽयं भवतु नः प्रीतः पद्महस्तो दिवाकरः। पद्महस्तः परं ज्योतिः परेशाय नमो नमः। अण्डयोने कर्मसाक्षिन् आदित्याय नमो नमः। कमलासन देवेश कर्मसाक्षिन् नमो नमः। धर्ममूर्ते दयामूर्ते तत्त्वमूर्ते नमो नमः। सकलेशाय सूर्याय सर्वज्ञाय नमो नमः। क्षयापस्मारगुल्मादि व्याधिहन्त्रे नमो नमः। सर्वज्वरहरं चैव सर्वरोगनिवारणं। स्तोत्रमेतच्छिवप्रोक्तं सर्वसिद्धिकरं परं। सर्वसम्पत्करं चैव सर्वाभीष्टप्रदायकं। ब्रह्मा विष्णुश्च रुद्रश्च ईश्वरश्च सदाशिवः। पञ्चब्रह्ममयाकाराः येन जाता नमामि तम्। कालात्मा सर्वभूतात्मा वेदात्मा विश्वतोमुखः। जन्ममृत्युजराव्याधि संसारभयनाशनः। ब्रह्मस्वरूप उदये मध्याह्ने तु सदाशिवः। अस्तकाले स्वयं विष्णुस्त्रयीमूर्तिः दिवाकरः। एकचक्रो रथो यस्य दिव्यः कनकभूषितः। सोऽयं भवतु नः प्रीतः पद्महस्तो दिवाकरः। पद्महस्तः परं ज्योतिः परेशाय नमो नमः। अण्डयोने कर्मसाक्षिन् आदित्याय नमो नमः। कमलासन देवेश कर्मसाक्षिन् नमो नमः। धर्ममूर्ते दयामूर्ते तत्त्वमूर्ते नमो नमः। सकलेशाय सूर्याय सर्वज्ञाय नमो नमः। क्षयापस्मारगुल्मादि व्याधिहन्त्रे नमो नमः। सर्वज्वरहरं चैव सर्वरोगनिवारणं। स्तोत्रमेतच्छिवप्रोक्तं सर्वसिद्धिकरं परं। सर्वसम्पत्करं चैव सर्वाभीष्टप्रदायकम्। ब्रह्मा विष्णुश्च रुद्रश्च ईश्वरश्च सदाशिवः। पञ्चब्रह्ममयाकाराः येन जाता नमामि तम्। कालात्मा सर्वभूतात्मा वेदात्मा विश्वतोमुखः। जन्ममृत्युजराव्याधि संसारभयनाशनः। ब्रह्मस्वरूप उदये मध्याह्ने तु सदाशिवः। अस्तकाले स्वयं विष्णुस्त्रयीमूर्तिः दिवाकरः। एकचक्रो रथो यस्य दिव्यः कनकभूषितः। सोऽयं भवतु नः प्रीतः पद्महस्तो दिवाकरः। पद्महस्तः परं ज्योतिः परेशाय नमो नमः। अण्डयोने कर्मसाक्षिन् आदित्याय नमो नमः। कमलासन देवेश कर्मसाक्षिन् नमो नमः। धर्ममूर्ते दयामूर्ते तत्त्वमूर्ते नमो नमः। सकलेशाय सूर्याय सर्वज्ञाय नमो नमः। क्षयापस्मारगुल्मादि व्याधिहन्त्रे नमो नमः। सर्वज्वरहरं चैव सर्वरोगनिवारणं स्तोत्रमेतच्छिवप्रोक्तं सर्वसिद्धिकरं परं। सर्वसम्पत्करं चैव सर्वाभीष्टप्रदायकं। ब्रह्मा विष्णुश्च रुद्रश्च ईश्वरश्च सदाशिवः। पञ्चब्रह्ममयाकाराः येन जाता नमामि तं। कालात्मा सर्वभूतात्मा वेदात्मा विश्वतोमुखः। जन्ममृत्युजराव्याधि संसारभयनाशनः। ब्रह्मस्वरूप उदये मध्याह्ने तु सदाशिवः। अस्तकाले स्वयं विष्णुस्त्रयीमूर्तिः दिवाकरः। एकचक्रो रथो यस्य दिव्यः कनकभूषितः। सोऽयं भवतु नः प्रीतः पद्महस्तो दिवाकरः। पद्महस्तः परं ज्योतिः परेशाय नमो नमः। अण्डयोने कर्मसाक्षिन् आदित्याय नमो नमः। कमलासन देवेश कर्मसाक्षिन् नमो नमः। धर्ममूर्ते दयामूर्ते तत्त्वमूर्ते नमो नमः। सकलेशाय सूर्याय सर्वज्ञाय नमो नमः। क्षयापस्मारगुल्मादि व्याधिहन्त्रे नमो नमः। सर्वज्वरहरं चैव सर्वरोगनिवारणं स्तोत्रमेतच्छिवप्रोक्तं सर्वसिद्धिकरं परं। सर्वसम्पत्करं चैव सर्वाभीष्टप्रदायकं। ब्रह्मा विष्णुश्च रुद्रश्च ईश्वरश्च सदाशिवः। पञ्चब्रह्ममयाकाराः येन जाता नमामि तं। कालात्मा सर्वभूतात्मा वेदात्मा विश्वतोमुखः। जन्ममृत्युजराव्याधि संसारभयनाशनः। ब्रह्मस्वरूप उदये मध्याह्ने तु सदाशिवः। अस्तकाले स्वयं विष्णुस्त्रयीमूर्तिः दिवाकरः। एकचक्रो रथो यस्य दिव्यः कनकभूषितः। सोऽयं भवतु नः प्रीतः पद्महस्तो दिवाकरः। पद्महस्तः परं ज्योतिः परेशाय नमो नमः। अण्डयोने कर्मसाक्षिन् आदित्याय नमो नमः। कमलासन देवेश कर्मसाक्षिन् नमो नमः। धर्ममूर्ते दयामूर्ते तत्त्वमूर्ते नमो नमः। सकलेशाय सूर्याय सर्वज्ञाय नमो नमः। क्षयापस्मारगुल्मादि व्याधिहन्त्रे नमो नमः। सर्वज्वरहरं चैव सर्वरोगनिवारणं स्तोत्रमेतच्छिवप्रोक्तं सर्वसिद्धिकरं परं सर्वसम्पत्करं चैव सर्वाभीष्टप्रदायकम्।